कृष्ण कृष्ण कृष्ण। अम्भोदस्य अम्भोदस्य अम्भोदस्य। भूषा भूषा भूषा। कृतनयन कृतनयन कृतनयन। नय नय नय। व्याहतिः व्याहतिः व्याहतिः। भार्गवस्य भार्गवस्य भार्गवस्य। प्राप्तां प्राप्तां प्राप्ताम्। आवेदयन्ती आवेदयन्ती आवेदयन्ती। प्रतिभटसुदृशां प्रतिभटसुदृशां प्रतिभटसुदृशाम्। उद्भटाम् उद्भटाम् उद्भटाम्। बाष्पवृष्टिं बाष्पवृष्टिं बाष्पवृष्टिं। निष्टप्त निष्टप्त निष्टप्त। अष्टापद अष्टापद अष्टापद। श्रीः श्रीः श्रीः। समं समं समं। अमर अमर अमर। चमू चमू चमू। गर्जितैः गर्जितैः गर्जितैः। उज्जिहाना उज्जिहाना उज्जिहाना। कीर्तिं कीर्तिं कीर्तिं। वह वह वह। केतकीभिः केतकीभिः केतकीभिः। प्रथयतु प्रथयतु प्रथयतु। सदृशीं सदृशीं सदृशीं। चञ्चला चञ्चला चञ्चला। चक्रधारा चक्रधारा चक्रधारा। कृष्णाम्भोदस्य कृष्णाम्बोधस्य कृष्णाम्बोधस्य। भूषा भूषा भूषा। कृतनयन कृतनयन कृतनयन। नय नय नय। व्याहतिर्भार्गवस्य व्याहतिर्भार्गवस्य व्याहतिर्भार्गवस्य। प्राप्तामावेदयन्ती प्राप्तामावेदयन्ती प्राप्तामावेदयन्ती। प्रतिभटसुदृशां प्रतिभटसुदृशां प्रतिभटसुदृशाम्। उद्भटां बाष्पवृष्टिम् उद्भटां बाष्पवृष्टिम् उद्भटां बाष्पवृष्टिम्। निष्टप्ताष्टापदश्रीः निष्टप्ताष्टापदश्रीः निष्टप्ताष्टापदश्रीः। समममरचमू समममरचमू समममरचमू। गर्जितैरुज्जिहाना गर्जितैरुज्जिहाना गर्जितैरुज्जिहाना। कीर्तिं वः केतकीभिः कीर्तिं वः केतकीभिः कीर्तिं वः केतकीभिः। प्रथयतु प्रथयतु प्रथयतु। सदृशीं सदृशीं सदृशीं। चञ्चला चक्रधारा चञ्चला चक्रधारा चञ्चला चक्रधारा। कृष्णाम्भोदस्य भूषा कृतनयननयव्याहतिर्भार्गवस्य। कृष्णाम्भोदस्य भूषा कृतनयननय व्याहतिर्भार्गवस्य। कृष्णाम्भोदस्य भूषा कृतनयननय व्याहतिर्भार्गवस्य। प्राप्तामावेदयन्ती प्रतिभटसदृशाम् उद्भटां बाष्पवृष्टिम्। प्राप्तामावेदयन्ती प्रतिभटसुदृशाम् उद्भटां बाष्पवृष्टिम्। प्राप्ता मा वेदयन्ती प्रतिभटसदृशाम् उद्भटां बाष्पवृष्टिम्। निष्टप्ताष्टापदश्रीः सममरचमू गर्जितैरुज्जिहाना। निष्टप्ताष्टापदश्रीः सममरचमू गर्जितैरुज्जिहाना। निष्टप्ताष्टापदश्रीः सममरचमू गर्जितैरुज्जिहाना। कीर्तिं वः केतकीभिः प्रथयतु सदृशीं चञ्चला चक्रधारा। कीर्तिं वः केतकीभिः प्रथयतु सदृशीं चञ्चला चक्रधारा। कीर्तिं वः केतकीभिः प्रथयतु सदृशीं चञ्चला चक्रधारा। कृष्णाम्भोदस्य भूषा कृतनयननयव्याहतिर्भार्गवस्य प्राप्ता मा वेदयन्ती प्रतिभटसदृशाम् उद्भटां बाष्पवृष्टिं। निष्टप्ताष्टापदश्रीः सममरचमू गर्जितैरुज्जिहाना। कीर्तिं वः केतकीभिः प्रथयतु सदृशीं चञ्चला चक्रधारा।